सर्वेभ्यो नमस्कारः। मम नाम युक्तिका। अहं भगवद्गीता श्लोकानि पठामः। अकीर्तिं च भूतानि कथयिष्यन्ति ते व्यव्ययम् सम्भवीतस्य चाकीर्ति मृडनादतिरिच्यते तं ततः कृपया विष्णुमश्रुपूर्णौकुलेक्षणं विषीदन्तमिदं वाक्यम् उवाच मधुसूदनः। न कर्तृत्वं न कर्माणि लोकस्य सृजति प्रभुः न कर्मफलसंयोगं स्वभवस्तु प्रवर्तते तं विद्या दुःखसंयोगं वियोगं योगसञ्जितः न निश्चयेन युक्तव्यो योगो निर्वाणचेतसा स एवं मया तेद्य योगप्रोक्तः पुरातनः भक्तोऽसि मे सखा चेति रहस्यं ह्येतदुत्तमम् मच्चित्तः सर्वदुर्गाणि मत्प्रसादात् तरिष्यसि अत चेत्त्वमहङ्कारं न शिरोषसि विनाङ्क्षसि शङ्करो नरकायेव कुलज्ञानं कुलस्य च पतन्ति पितरो ह्येषां लुब्धपिण्डोदकक्रिया य इदं परमं गुह्यं मद्भक्तेष्वभिधास्यति भक्तिं मयि परां कृत्वा मामेव शक्य संशयः य एवं वेत्ति पुरुषं प्रकीर्तिं च गुणैः सह सर्वदा वर्तमानोऽपि न स भूयोऽभिजायते तच्च संस्मृत्य रूपमद्यद्भुतं हरे विस्मयो मे महान् राजन् हृष्यामि च पुनः पुनः न कर्मणामनारम्भं निष्कर्म्यं पुरुषं श्नुते न च सन्न्यासनदेव सिद्धिं समाधिगच्छति ततः पदं तत्परिमार्गितत्वं यस्मिन् गता न निवर्तन्ति भूयः तमेव चाद्यं पुरुषं प्रपद्ये यथा प्रवृत्ति प्रस्तुता पुराणी न काङ्क्षे विजयं कृष्ण न च राज्यं सुखानि च किं नो राज्येन गोविन्द किं भोगे जीवितेन वा वक्तुमर्हस्य शेषेण दिव्यशात्मविभूतयः याभिर्विभूतभिर्लोकान् इमां त्वं व्याप्य तिष्ठसि सङ्कल्पप्रभवान् कामान् त्यक्त्वा सर्वान् शीशतः मनसैवेन्द्रियग्रामं विनियम्य समन्ततः तथा शङ्काश्च भयाश्च पनवानकगोमुखः सहसैवाभ्यहन्यन्ता सशब्दस्त्वं लोभवत् तथा श्वेत अहेर्युक्ते महति शन्दने स्थितौ माधवाः पाण्डवश्चैव दिव्यौ शङ्कौ वृदतत्मतुः तत्रैवं सति कर्तारम् आत्मानं केवलं तु यः पश्यकृतबुद्धित्वान् न स पश्याति दुर्मति तदित्यानाभिसान्धाय फलं यज्ञतपक्रियः दानक्रियश्च विविधाः क्रियन्ते मोक्षक्षिभिः बन्धुरात्मात्मनस्तस्य येन आत्मैव नज्जितः अनत्मानस्तु शत्रुत्वे वर्तेतात्मैव शत्रुवत् तद्बुद्ध्यस्तत् आत्मनस्तन्निष्ठस्तत्परायणः गच्छन्त्य पुनरावृत्तिं नानानि दूतकल्मषः शक्नोति हैव यस्सोदं तच्छरीरविमोक्षणत् कामक्रोधोद्भवं वेगं सयुक्ता स सुखी नरः राजसी प्रलयं गत्वा कर्मसङ्गीषु जायते तदा प्रौलीनस्तमासि मूढयोगेषु जायते तद्विद्धि प्रणिपातेन परिप्रश्नेन सेवया उपदेक्षन्ति ते ज्ञानं ज्ञानिनस्तत्त्वदर्शिनः न चेदद्विद्मः कतरन्नो गरीयो यद्वा जयेमा यदि वा नो जयेयुः यनेव हत्वा न जिजीविषाम तेव स्थिता प्रामुखे धार्तराष्ट्र। धन्यवादः। ततः स विस्मयाविष्टो कृष्णरूमाण्डनुञ्जयः प्रणम्य शिरसा देवं कृतजालिर्रभाषत तत्त्ववित्तु महाबाहो कुलकर्म विभोगया गुणागुणेषु वर्तन्त इति मत्वा न सज्जते न च तस्मान् मनुष्येषु कश्चिन्मे प्रियो कृत्तमः भविता न च मे तस्मादन्यप्रियतरो भुवि वक्त्राणि ते त्वर्मणा विशन्ति दंष्ट्राकरालानि भयानकानि केचिद् विलग्ना दशान्तरेषु सान्द्रिशयन्ति चूर्णितेरुत्तमाङ्गे गतसङ्गस्य मुक्तस्य ज्ञानावस्थितचेतसा यज्ञयाचरतः कर्म समग्रं प्रवीर्यते तत्र सत्वं निर्मलत्वत् प्रकाशकं मनामयं सुखसङ्गेन वर्णानि ज्ञानसङ्गेन चानघ गतिर्भर्ता प्रभुः साक्षी निवासः शरणं सुहृत् प्रभवः प्रलयस्थानं निदानं बीजमव्ययम्
मच्चित्ता मद्गत प्राण बोधयन्तः परस्परं कथयन्तश्च मां नित्यं तुष्यन्ति च नमन्ति च चञ्चलं हि मनः कृष्ण प्रमतिबलवदृढं तस्यहं निग्रहं मन्ये वायुरिव दुष्करम् मत्कर्म कृन्मत्परमो मद्भक्त संगवर्जिता निर्वैर सर्वभूतेषु यसमामिति पाण्डवा वायुर्यमोऽग्निर्वरुणः शशाङ्क प्रजापतिस्त्वं प्रपतिर्महश्च नमो नमस्तेस्तु सहस्रकृत्वा पुनश्च भूयोऽपि नमो नमस्ते तत्र पश्यास्ति तन्पार्थ पितृन्नत पितामहन् आचार्यन् मोतुलान् भ्रातॄन् पुत्रान् पौत्रान् सखिं तथा तत्क्षेत्रं यच्च यादृक् च यद्विकारी यतश्च यत् स च यो यत्प्रभावश्च तत्समासीन मे शृणु न च मस्तानि भूतानि पश्य मे योगमैश्वरं भूतभृन्न च भूतस्थो ममात्मा भूतभावना न च मां तानि कर्माणि निबध्नन्ति धनुञ्जयः उदासीनो वदासीनं आसक्तिं तेषु कर्मसु सन्नियमेन्द्रियग्रामं सर्वत्र समबुद्धया ते प्राप्नुवन्ति मामेव सर्वभूतैः ते रता तत्रैकस्थं जगत्कृष्णं प्रभैभक्तं अनेकदा अपश्यन् देवदेवस्य शरीरे पाण्डवस्तदा दंष्ट्राकराळानि च ते मुखानि दृष्ट्वैव कालानलसन्निभानि दिशो न जाने न लभे च शर्मा प्रसीद देवेश जगन्निवास संन्यासं कर्मणां कृष्ण पुनर्योगं च शांससि यच्चर्यायेतयोरेकं तन्मे ब्रूहि सुनिश्चितं मत्तः परतरं नन्यात् किञ्चिदस्ति धनञ्जयः मयि सर्वमिदं प्रोक्तं सूत्रे मणिगणा इव वसांसि जीर्णानि यतद्विहाय नवानि गृह्णाति नरोपराणि तथा शरीराणि विहाय जीर्णा यन्यानि संयाति नवानि देहि हतो वा प्राप्स्यसे स्वर्गं जित्वा वा भोक्ष्यसे महीं तस्मादुत्तिष्ठ कौन्तेय युद्धया कृतनिश्चया येनं वित्ति हन्तारं यश्चैनं मन्यते हतम् उभौ तौ न विजानीतो नायं हन्ति न हन्यते तत्रैकाग्रं मनः कृत्वा यतचित्तेन्द्रियक्रियः उपविश्यासने यञ्ज्यात् योगम् आत्मविशुद्धये यं यं वापि स्मरन् भावं त्यजत्यन्ते कलेवरं तं तमेवैति कौन्तेय सदा तद्भावभाविता तत्र అతి తక్కువ సమయంలో మీ వ్యాపార సామ్రాజ్యాన్ని పెంచుకోవాలనుకుంటున్నారా? తక్కువ ఖర్చుతో ఎక్కువ పబ్లిసిటీ చేయాలనుకుంటున్నారా? అయితే ఇంకెందుకు ఆలస్యం? మీ జేఎన్టీవీ తెలంగాణ ఛానల్లో అతి తక్కువ ఖర్చుతో ప్రకటనలు ఇవ్వండి. అత్యధిక లాభాలను సాధించుకోండి. వ్యాపార, వాణిజ్య, పాఠశాలలు, వైద్యశాలలు, హోటళ్లు, వస్త్ర దుకాణాలు, అన్ని రకాల వ్యాపార ప్రకటనల కొరకు సంప్రదించండి. మా ఫోన్ నంబర్స్ 8558288081 9247896607. Hi! Subscribe to JNTV Telangana. Don't forget to like the video and to get the notification of our